नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो
ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं
परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो
सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेसिं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेसिं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेसिं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेसिं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेसिं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेसिं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेसिं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेसिं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेसिं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेसिं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेसिं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं
पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं
परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम्
नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो
पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं
परमभावै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम्। नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोये सर्वसाहुनं ऐसो पञ्चनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमभावै मङ्गलम्।
नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम् नमो अरिहन्तानं नमो सिद्धानं नमो आयर्यानं नमो वज्रायानं नमो लोय सर्वसाहुनं ऐसो पंचनमुकारो सर्वपावपनाशनो मङ्गलानं च सर्वेशं परमं हवै मङ्गलम्